यः परमं तपः। भाषाप्रवेशपुस्तकस्य 18तमे पाठे अहं भाविनपाठकः भवतां हार्दं स्वागतं करोमि। अद्य वयं सप्तमी विभक्तिं पठिष्यामः। पादपः, हस्तः। पादपः हस्ते अस्ति। पादपः कुत्र अस्ति? पादपः हस्ते अस्ति। जलं, चषकः। जलं चषके अस्ति। जलं कुत्र अस्ति? जलं चषके अस्ति। दूरभाषः, कोशः। दूरभाषः कोशे अस्ति। नर्तकी, मंचः। नर्तकी मंचे नृत्यति। नर्तकी कुत्र नृत्यति? नर्तकी मंचे नृत्यति। वृक्षः, वृक्षे किं किम् अस्ति? फलानि वृक्षे सन्ति। फलानि कुत्र सन्ति? फलानि वृक्षे सन्ति। तथैव नीडः वृक्षे अस्ति। वानरः वृक्षे अस्ति। शाखाः वृक्षे सन्ति। लताः वृक्षे सन्ति। पुष्पाणि वृक्षे सन्ति। काकः वृक्षे अस्ति। पर्णानि कुत्र सन्ति? पर्णानि वृक्षे सन्ति। सर्पः कुत्र अस्ति? सर्पः वृक्षे अस्ति। शुकः कुत्र वसति? शुकः वृक्षे वसति। तथैव वयं सप्तमी विभक्तेः एकवचनस्य रूपाणाम् अभ्यासं कुर्मः। यथा प्रकोष्ठः, प्रकोष्ठे। प्रकोष्ठे किं किम् अस्ति? प्रकोष्ठे आसन्दः अस्ति। प्रकोष्ठे वातायनम् अस्ति। प्रकोष्ठे व्यजनम् अस्ति। इसी तरह हम दिए गए शब्दों पर से मौलिक वाक्य बनाए। यथा देवालये। देवालये प्रतिमा अस्ति। देवालये भक्ताः सन्ति। देवालये पुष्पाणि सन्ति। तथैव समुद्रः, समुद्रे। समुद्रे किं किम् अस्ति? चिन्तयामः, वदामः च। स्यूते, आसन्दे, घटे, कार्यालये, ग्रन्थे, कण्डोले, देशे, कटे, विद्यालये। विद्यालये शिक्षकाः सन्ति। विद्यालये छात्राः पठन्ति। एवं शब्दानां प्रयोगं कृत्वा वाक्यानि रचयामः। अग्रे अभ्यासं कुर्मः। भोजनं, स्वादिष्टं भोजनं। भोजनं कुत्र अस्ति? स्थालिका। भोजनं स्थालिकायाम् अस्ति। मधुरं स्थालिकायाम् अस्ति। ओदनं स्थालिकायाम् अस्ति। भोजनं कुत्र अस्ति? स्थालिकायां। स्थालिका स्थालिकायां। तथैव
अन्यरूपाणाम् अभ्यासं कुर्मः। यथा कपाटिका कपाटिकायां, कक्ष्या कक्ष्यायां, वाटिका वाटिकायां। वाटिकायां किं किम् अस्ति? वाटिकायां वृक्षाः सन्ति, वाटिकायां खगाः सन्ति, वाटिकायां तडागः अपि अस्ति। सभा सभायां, शाला शालायां, पाकशाला पाकशालायां। तथैव अन्यशब्दानां प्रयोगं कृत्वा वाक्यानि रचयामः। पत्रिकायां, मालायां, पेटिकायां, सञ्चिकायां, मालायां, उत्पीठिकायां, दिनदर्शिकायां, शाखायां, वार्तायां, परीक्षायां। नौका, नदी। नौका कुत्र तरति? नौका नद्यां तरति। पुनः पूरणी, लेखनी। पुनः पूरणी कुत्र अस्ति? पुनः पूरणी लेखन्याम् अस्ति। तथैव दीर्घ इकारान्त स्त्रीलिंग शब्दानाम् अभ्यासं कुर्मः। यथा लेखनी लेखन्यां, द्रोणी द्रोण्यां, कूपी कूप्याम्, अङ्गुली अङ्गुल्यां। तथैव घट्यां, वीथ्यां, प्रदर्शिन्यां, काश्यां, देहल्यां। देहली अस्माकं राजधानी। देहल्यां किं किम् अस्ति? देहल्यां संसद् भवनम् अस्ति। देहल्यां कमलमन्दिरम् अस्ति। यमुना कुत्र अस्ति? यमुना देहल्याम् अस्ति। तथैव दूरवाण्यां, दर्व्यां, सूच्यां। दिए गए दीर्घ ईकारांत स्त्रीलिंग शब्दों का प्रयोग करके तथा अन्य शब्दों का प्रयोग करके हम वाक्य रचना करें। अग्रिमम् अभ्यासं कुर्मः। ध्यानेन वाक्यानि उच्चैः पठन्तु, अवगच्छन्तु च। नर्तकी मंचे नृत्यति। नर्तकी कुत्र नृत्यति? नर्तकी मंचे नृत्यति। बालः कुत्र निद्राति? बालः पर्यङ्के निद्राति। छात्राः कुत्र पठन्ति? छात्राः विद्यालये पठन्ति। इसी तरह नौका नद्यां चलति। औषधं कूप्याम् अस्ति। शिशुः प्रेङ्खायाम् अस्ति। देवः मन्दिरे अस्ति। इदानीं पर्यन्तं वयं सप्तमी विभक्तेः एकवचनस्य अभ्यासं कृतवन्तः। अधुना वयं सप्तमी विभक्तेः द्विवचनस्य बहुवचनस्य अपि अभ्यासं करिष्यामः। यथा अकारान्त पुल्लिंग देव शब्दः, तस्य सप्तमी विभक्तेः रूपाणि भवन्ति देवे, देवयोः, देवेषु। इसी तरह अन्य उदाहरणों का प्रयोग करके हम सप्तमी विभक्ति के एकवचन, द्विवचन तथा बहुवचन के रूपों का रचना करेंगे और उसका अभ्यास करेंगे। अकारांत नपुंसकलिंग वन शब्दः, वने, वनयोः, वनेषु। तथैव गृहे, गृहयोः, गृहेषु। मुखे, मुखयोः, मुखेषु। ह्रस्व इकारांत पुल्लिंग कवि शब्दः, सप्तमी विभक्ति कवौ, कव्योः, कविषु। अग्नौ,
अग्न्योः अग्निषु, हरौ हर्योः हरिषु। उकारांत पुल्लिंग गुरु शब्द, गुरौ गुरुवोः गुरुषु, वटौ वट्वोः वटुषु, तरौ तर्वोः तरुषु। ऋकारांत पुल्लिंग नेतृ शब्द, नेतरी नेत्रोः नेतृषु, वक्तरी वक्त्रोः वक्तृषु। ह्रस्व उकारांत नपुंसकलिंग वस्तु शब्द, वस्तुनि वस्तुनोः वस्तुषु। इसी तरह शब्दकोश के अनेक शब्दों का हम अभ्यास कर सकते हैं। आकारांत स्त्रीलिंग माला शब्द, मालायां मालयोः मालासु। इसी तरह पत्रिकायां पत्रिकयोः पत्रिकासु। ह्रस्व इकारांत मति शब्द, मति शब्द के सप्तमी एक वचन में दो रूप मिलते हैं, मत्याम मतौ च। मत्याम मतौ एक वचने, द्विवचने मत्योः, बहुवचने मतिषु। तथैव तिथ्यां तिथौ, तिथ्योः तिथिषु। दीर्घ इकारांत स्त्रीलिंग देवी शब्द, दिव्यां देव्योः देवीषु, जनन्यां जनन्योः जननीषु। ऋकारांत स्त्रीलिंग मातृशब्द, मातरी मात्रोः मातृषु। ह्रस्व इकारांत धेनु शब्द, ह्रस्व इकारांत स्त्रीलिंग शब्द की तरह ह्रस्व उकारांत स्त्रीलिंग शब्द में भी वैकल्पिक रूप मिलते हैं, यथा धेन्वां धेनौ, द्विवचने धेन्वोः धेनुषु। दीर्घ उकारांत स्त्रीलिंग वधू शब्द, वध्वां वध्वोः वधूषु। चतुर्थः अभ्यासः। प्रथमं वाक्यं, सन्यासी कुत्र कटं प्रसारयति। कोष्ठके दत्तस्य शब्दस्य सप्तमी विभक्तेः रूपम् अस्माभिः लेखनीयम् अस्ति। सन्यासी कुट्टी में कटं प्रसारयति। तथैव गंगोत्री कुत्र अस्ति। गंगोत्री गिरौ अस्ति। जलं भूमौ स्रवति। हंसाः वाप्यां तरन्ति। इदानीं कोष्ठके पश्यन्तु। अत्र पुराणशब्दस्य बहुवचनस्य रूपं दत्तम् अस्ति। अतः पुराणशब्दस्य सप्तमी विभक्तेः बहुवचनस्य रूपम् अस्माभिः रचनीयम् अस्ति। पुराणशब्दस्य सप्तमी विभक्तेः रूपाणि सन्ति पुराणे, पुराणयोः, पुराणेषु। बहुवचनस्य रूपं पुराणेषु, कथाः पुराणेषु सन्ति। इसी तरह वानराः वृक्षेषु उत्पतन्ति। पक्षिणः शाखासु उपविशन्ति। इसी तरह पुस्तक में दिए गए वाक्यों का हम अभ्यास करेंगे। अग्रिमः अभ्यासः। कोष्ठके केचन शब्दाः दत्ताः सन्ति। इन शब्दों का प्रयोग करके जल कहाँ पर है और कहाँ पर नहीं है वह हमें लिखना है। यथा
चषके जलम अस्ति, घटे जलम अस्ति, लेखन्यां जलम नास्ति। उदाहरणं पश्यन्तु। जलम चषके भवति, जलम अग्नौ न भवति। तथैव जलम वाप्याम् अस्ति, जलम घट्याम नास्ति। इसी तरह कोष्ठक में दिए गए सारे शब्दों का प्रयोग करके वाक्य बनाइए और लिखिए। अन्यः अभ्यासः। कोष्ठकदत्तशब्दानां प्रयोगं कृत्वा मौलिकवाक्यरचनां कुर्वन्तु। उदाहरणम् अत्र दत्तमस्ति। कोलाहलः मेलायां भवति। तथैव भ्रमरः पुष्पे उपविशति। विमानम् आकाशे गच्छति। पक्षी आकाशे गच्छति। वानरः वृक्षे उपविशति। एवं सर्वेषां शब्दानां प्रयोगं कृत्वा वाक्यानि रचयन्तु। सप्तमः अभ्यासः। इदानीं पर्यन्तं वयं केवलम् एकवचनस्य अभ्यासं कृतवन्तः। अत्र वयं द्विवचनस्य बहुवचनस्य च अभ्यासं करिष्यामः। कन्दुके स्यूतौ स्तः। कन्दुके अर्थात द्वे कन्दुके। स्यूतौ इति द्विवचनस्य रूपम् अस्ति। तर्हि स्यूतः इति शब्दस्य सप्तमी विभक्ति द्विवचनस्य रूपं भवति स्यूतयोः। अतः कन्दुके स्यूतयोः स्तः। कङ्कणे हस्तयोः स्तः। तथैव जनाः वाटिके सन्ति। जनाः वाटिकयोः सन्ति। एवमेव वयं बहुवचनस्य अभ्यासं करिष्यामः। सर्पः कुत्र कुत्र सञ्चरति इति चित्रं दृष्ट्वा वाक्यानि रचयन्तु। सर्पः गिरिषु सञ्चरति। सर्पः कन्दरासु सञ्चरति। सर्पः बिलेषु सञ्चरति। एवं अन्यानि उदाहरणानि रचयामः, लिखामः च। अग्रिमः अभ्यासः। जनाः उपविशन्ति। जनाः भ्रमन्ति। जनाः कुत्र उपविशन्ति, जनाः कुत्र भ्रमन्ति इति कोष्ठकं दृष्ट्वा वाक्यानि रचयन्तु। यथा जनाः आपणेषु उपविशन्ति। जनाः मार्गेषु भ्रमन्ति। जनाः कार्यालयेषु उपविशन्ति। जनाः उद्यानेषु भ्रमन्ति। चिन्तयामः, भवान् समग्रे भारते भ्रमणं कृतवान्। कुत्र कुत्र भवान् किं दृष्टवान् इति लिखन्तु। यथा अहं देहल्यां संसद्भवनं दृष्टवान्। यदि भवती महिला अस्ति, यदि आप महिला है तो दृष्टवान नहीं परंतु दृष्टवती ऐसा लिखेंगे। यथा अहम देहल्यां संसद्भवनं दृष्टवती। पुरुषस्य कृते दृष्टवान स्त्रीलिंगे दृष्टवती। अहम देहल्यां अक्षरधाम इति मंदिरं दृष्टवान्। अहम देहल्यां कमलमन्दिरं दृष्टवान् इति। एवं
विंशतिवाक्यानि रचयामः। हमारे सबके घर में छोटे बच्चे होते हैं, सारी चीज़ें इधर उधर रख देते हैं। तो ऐसा एक छोटा बच्चा सारी चीज़ें कहाँ पर रख देता है, ऐसा हम सोचकर 12 वाक्य बनाए। भवतां गृहे शिशुः अस्ति, सः सर्वाणि वस्तूनि इतस्ततः स्थापितवान् इति चिन्तयतु। अधुना किं कुत्र स्थापनीयम् इति 12 वाक्यानि लिखन्तु। शिशुः लवणम् उत्पीठिकायां स्थापयतु। पुस्तकं कपाटिकायां स्थापयतु। क्रीडनकं कपाटिकायां स्थापयतु। एवं 12 वाक्यानां रचनां कुर्मः, लिखामः च। अधुना सप्तमी विभक्तेः सर्वनामरूपाणां वयम् अभ्यासं करिष्यामः। एतत् सर्वनाम्नः पुल्लिङ्गे नपुंसकलिङ्गे च सप्तमी विभक्तौ समानानि रूपाणि भवन्ति, यथा एतस्मिन्, एतयोः, एतेषु। स्त्रीलिङ्गे एतस्याम्, एतयोः, एतासु। तथैव तत् इति सर्वनाम्नः पुल्लिङ्गे स्त्रीलिङ्गे च तस्मिन्, तयोः, तेषु। स्त्रीलिङ्गे तस्यां, तयोः, तासु। किं सर्वनाम्नः पुल्लिङ्गे नपुंसकलिङ्गे च कस्मिन्, कयोः, केषु। स्त्रीलिङ्गे कस्यां, कयोः, कासु। भवत्सर्वनाम्नः पुल्लिङ्गे रूपं भवति भवान्, स्त्रीलिङ्गे रूपं भवति भवती। पुल्लिङ्गे सप्तमी विभक्तेः रूपं भवति भवती, भवतोः, भवत्सु। स्त्रीलिङ्गे भवत्यां, भवत्योः, भवतीषु। तथैव सर्व इति अस्य पुल्लिङ्गे नपुंसकलिङ्गे च रूपाणि भवन्ति सर्वस्मिन्, सर्वयोः, सर्वेषु। स्त्रीलिङ्गे सर्वस्यां, सर्वयोः, सर्वासु। अस्मत् सर्वनाम्नः रूपाणि सन्ति मयि, आवयोः, अस्मासु। युष्मत् सर्वनाम्नः त्वयि, युवयोः, युष्मासु। इदानीं विशेषप्रयोगं पश्यामः। प्रीतिः, स्नेहः, भक्तिः, आदरः, विनयः, नम्रता इत्यादीनां प्रयोगे यत्र प्रीतिः, यत्र स्नेहः, यत्र भक्तिः, तत्र सप्तमी विभक्ति प्रयोगः भवति। यथा नरेन्द्रः एतस्मिन् विनयं प्रदर्शयति। एषः एतत् सर्वनाम्नः पुल्लिङ्गस्य प्रथमा विभक्तेः रूपम् अस्ति। तर्हि एतत् सर्वनाम्नः पुल्लिङ्गे सप्तमी विभक्तेः एकवचनस्य रूपं भवति एतस्मिन्। तथैव नरेन्द्रः तस्मिन् आदरं प्रकटयति। नरेन्द्रः त्वयि वात्सल्यं प्रदर्शयति। एवं अन्यानि उदाहरणानि रचयामः, वदामः च। अंगे ग्रहणं, ताडने च अपि सप्तमी विभक्तेः प्रयोगः भवति। यथा उदाहरणं पश्यन्तु। शत्रुः तं कण्ठः गृह्णाति। शत्रुः तं कण्ठे गृह्णाति। तथैव शिक्षकः एतं कपोले ताडयति। शिशुः मातरं केशेषु गृह्णाति। एवं अन्येषां
वाक्यानाम् अभ्यासं कुर्मः। निपुण, कुशल, पंडित, प्रवीण, पटुः इत्यादीनां प्रयोगे अपि यत्र कुशलता यत्र निपुणता तत्र सप्तमी विभक्ति प्रयोगः भवति। यथा जगन्नाथस्य कुशलता व्यवहारे अस्ति। जगन्नाथः व्यवहारे कुशलः, सः जीवने अग्रेसरः, कुमारः रणे शूरः। एवं सर्वेषां वाक्यानाम् अभ्यासं कुर्मः। इदानीं कतिपयश्लोकान् उच्चैः गायामः, अवगच्छामः च। कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले सदा गौरी, प्रभाते करदर्शनम। इस श्लोक में हम सप्तमी विभक्ति के रूपों को ढूंढेंगे और उसका अर्थ ग्रहण करने का प्रयत्न करेंगे। द्वितीयः श्लोकः। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, सज्जना नहि सर्वत्र चंदनं न वने वने, मातृवत्परदारेषु परद्रव्येषु लोष्टवत्, आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः, उदये सविता रक्तः रक्तश्चास्तमने तथा, संपत्तौ च विपत्तौ च महताम् एकरूपता, सतेषु जायते शूरः सहस्रेषु च पंडितः, वक्ता दशसहस्रेषु दाता भवति वा न वा। एवं एतेषां श्लोकानाम् उच्चैः वयं गायनं कुर्मः, सप्तमी विभक्ति रूपाणां चयनं कुर्मः, अर्थस्य अवगमनं कुर्मः। धन्यवादः, शुभकामनाः।